व्याख्या मुद्रां करसरसयै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीश। दोर्भिर्युक्ता चतुर्भिर्स्फटिकमणिमयीमक्षमाला दधाना हस्ते नैकेन पद्मं सितमपि शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। एतस्मिन् आमुखपटले सम्बद्धाः समेऽपि विद्वांसः प्रियांसः छात्राः जिज्ञासवः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अद्य पुनः महाभाष्य व्याख्यानं प्रारभते। इतः पूर्वं प्रथमाध्यायस्य प्रथमपादस्य यानि यानि सूत्राणि सन्ति येषु महाभाष्य ग्रन्थः वर्तते तानि सर्वाणि प्रथमात् आह्निकात् नवम आह्निकं पर्यन्तं व्याख्यानं संजातमासीत् पूर्वमेव। अद्यतः पुनः प्रथमाध्यायस्य द्वितीयपादस्य यः भाष्यग्रन्थः वर्तते तत्र तस्मिन् विषये किञ्चित् अयं जनः समेषां परिज्ञानाय कामपि चर्चां विदधाति। महाभाष्यग्रन्थः यद्यपि सर्वेषु सूत्रेषु नैवोपलभ्यते तथापि यत्किञ्चिदपि उपलभ्यते तत् महद्रत्नमेव वर्तते येन सम्यक् बोधः भवति तस्य सूत्रस्य। अद्य सूत्रं वर्तते प्रथमं सूत्रम् एतस्य पादस्य गां कुटादिभ्यो णिन्नित् इति। एतस्य सूत्रस्य पूर्वं स्वरूपं किमस्ति कीदृशं तस्य तत्र तात्पर्यं वर्तते कश्चार्थः इति तावत् विचार्यते। सिद्धान्तकौमुद्याम् एतस्य वृत्तिर्वर्तते गाङ्गादेशात् कुटादिभ्यश्च परे णितः प्रत्ययः ङितः स्युः इति। अत्र गाङ् इति पदेन कस्य ग्रहणं स्यात्? कुटादि पदेन तु तत्र ज्ञानं भवत्येव। कुटप्रभृतयः ये धातवः सन्ति कुटादिगणे पठिताः तेषां कुटादित्वेन ग्रहणं भवति। गाङ् इति पदेन कस्य ग्रहणं स्यात् एतावत् विचारः। अत्र विषये तावत् यः विचारः वर्तते तत्पूर्वं करणीयमस्ति। अत्र गाङ् इति स्वरूपेण स्वरूपद्वयस्य प्राप्तिर्भवति। गाङ् इति इगो गाङ् अत्र एवं रूपेण अदादि प्रकरणे एकं सूत्रं वर्तते यः इङः स्थाने गाम् इति आदेशं विदधाति। सूत्रमस्ति गाङ् लिटि इति। अपरसूत्रं वर्तते विभाषा लुङ् लृङोः इति। यः गाङ् इति आदेशं विदधाति।
एका गांग इति अन्यत्र धातुः अपि वर्तते, तस्य धातोः ग्रहणं भवति न भवति इति तावत् विचार्यते। गांगतो इति धातुः अस्ति। अनया रीत्या गांग इति धातोः ग्रहणं स्यात्, गांगादेशस्य ग्रहणं कथं स्यात् इति तावत् विचारः। कुटादिति पदेन यत्र कुट धातुः वर्तते अनन्तरं कः धातुः यावत् तस्य अधिकारः स्यात् इत्यपि विचारः भवति। अत्र एतत् सूत्रस्य व्याख्यानं वर्तते, तत्पूर्वं करणीयमस्ति। ञ च ण्य च इति ण्यौ तौ इतौ यस्य सः इणित्, स न भवति इत्येते अणित्। गांग च कुटादयश्च इति गांग कुटादयः तेभ्यः गांग कुटादिभ्यः। अत्र गांग इत्यत्र ङकारः अनुबन्धः वर्तते। अत्र गांगादेशस्य इत्यस्य ग्रहणं यद् वर्तते तत्र व्याख्यानात् अत्र च इङ्गो गांग लिटि इत्यत्रापि विभाषाव लुङ्दृको इत्यत्रापि तस्य चरितार्थाय गांग इति पदेन गांगादेशस्य ग्रहणं भवति। यद्यपि इण धातुः अपि गा इति आदेशः भवति, किन्तु गांग इत्यत्र अनुबन्ध निर्देशात् इणादेशस्य गा इत्यस्य ग्रहणं न भवति, अपि तु गांग इङ्गादेशस्य गांग इत्यस्य ग्रहणं भवति। अत्र एकः प्रश्नः भवति, यत् गांग इति पदेन तत्र गांग गतौ हि धातोः ग्रहणं कथं न भवेत्, कथं न भवति तस्य ग्रहणं? तत्र कारणं वर्तते, यत्र ङितकरणं तत्र किमपि कार्यं विधातुं चरितार्थं वर्तते, तत्र तस्य अन्यस्य कार्यस्य पुनः विधातुं तथा ग्रहणं न भवति। गांगतौ इत्यत्र किमस्ति, अत्र ङकारः आत्मनेपद विधानार्थं चरितार्थः वर्तते। इङ्गादेशस्य यः गांगकारः गांगः गकारः तत् आत्मनेपद प्रापकत्वेन चरितार्थः नास्ति। तर्हि अत्र कथं गांगादेशे सति आत्मनेपदं स्यात्? तत्रोच्यते अस्थानेद्भावेन। यतोहि इङ्गः स्थाने गांग इति आदेशः भवति, तत्र इङ्गः यद् ङित्करणं वर्तते तन्निष्ठः यः धर्मः सः धर्मः गांग इत्यत्रापि दृश्यते। तो तस्मादेव हेतुना अत्र आत्मनेपदत्वं स्यात्। गांग इत्यत्र ङित्करणं भिन्नार्थस्य प्रतिपादनाय विद्यते। एतदर्थम् अत्र गांगादेशस्यैव ग्रहणं क्रियते, अन्यस्य ग्रहणं न क्रियते। एवं सामान्येन विचारः भवति। अत्र कुटादि इत्यस्य कस्य ग्रहणं स्यात्? केचन एतस्य भिन्नं व्याख्यानं विदधति। कुट आदिर्येषां ते कुटादयः इति एकः समासः, अपरश्च कुटस्य आदि कुटादि, कुटादिश्च कुटादयश्च इति कुटादयः। एवं रूपेण तत्र समासद्वयं बहुव्रीहि समासः, अनन्तरं तत्र इतरेतर द्वन्द्व समासद्वयं कुर्वन्ति। तेन किमायाति?
यदा कुटस्य आदि कुटादि क्रियते तथा कुट धातोः पूर्वः धातुः भवति लिख धातुः तस्यापि ग्रहणं भवति तर्हि तत्र ङित्वात् गुणकार्यं तत्र न भवति लिखनम् इति प्रयोगः इत्यस्य सिद्धिर्भवति इति ते वदन्ति। तदुचितं नास्ति यतोहि तत्र रलुपिधाधलादे संस् इति सूत्रेणैव तत्र ङित्वात् तत्र स्यादेव स्वयमेव तदर्थम् अत्र एवं रूपेण व्याख्यानम् उचितं नास्ति इति व्याख्यातारः इत्थं व्याख्यातवन्तः सन्ति। अधुना वयम् आगच्छामः भाष्ये कीदृशः विचारः वर्तते तस्य। भाष्यकारः तत्र पूर्वं वाक्यं विदधाति वार्तिकमस्ति ङित् किद् वचने तयोरभावाद् अप्रसिद्धिः। ङित् किद् वचने तयोः अभावात्, तयोः अभावात् इत्यस्य किं तात्पर्यम्? तयोरभाव इत्यस्य ङकार ककारयोरभावात् ङित्व कित्वयोः अप्रसिद्धिः। यदा ङकारः स्यात् तस्य इत् संज्ञा स्यात् तदा ङित्वं भवेत्, यदा ककारः इत् संज्ञकः स्यात् तदा कित्वं स्यात्। अत्र कथं भवितुमर्हति? सतां ह्यभिसंबन्धः शक्यते कर्तुम्, अर्थात विद्यमानानामेव अभिसंबन्धः भवितुमर्हति। अत्र तु न च ङकारः वर्तते न च ककारः, न चात्र ङकार ककारौ इतौ पश्यामः। यथा उदाहरण भाष्यकारः वदति चित्रगुः देवदत्तः इत्यत्र। तो चित्राः गावः यस्य सः चित्रगुः, अर्थात यस्य गावः भवन्ति स एव चित्रगुः इति भवितुमर्हति। यस्य ता गावः भवन्ति स एव ताभिः शक्यते अभिसंबन्धम्। अतः चित्रगुः स्वामी अत्र स्वस्वामी भाव संबंध तस्य संबंधः जायते। अत्र ङकारः नास्ति ककारः नास्ति, तर्हि अत्र ङित् विधानं किद् विधानं तत्र व्यर्थमेव वर्तते। अत्र प्रश्नः भवति यत् ङाङ्कुटादिभ्यो ङित् इति सूत्र व्याख्याने भाष्यकारः पूर्वमेव ङकार णकार विषये यया ङकार ककार विषये चिन्तनं करोति तस्य तात्पर्यं किमस्ति? एतस्य सम्यक् विचारः तत्र कैयटेन क्रियते। कैयटः कथयति एतस्य सूत्र विचार विषये चत्वारः पक्षाः लक्षिताः वर्तन्ते। के च ते पक्षाः? तत्र प्रथमः पक्षः भवति ङित्व कित्व संबंध प्रतिपादनम्। द्वितीयः पक्षः भवति ङित्व कित्व संबंध भावनम्। तृतीयः पक्षः भवति ङित् इति कित् इति संज्ञा विधानम्। अपरः पक्षः भवति चतुर्थः अतिदेश विधानम्, अर्थात् ङिद्वद् भाव विधानं किद्वद् भाव विधानम् इति। एतेषु सर्वेषु पक्षेषु भाष्यकारः सम्यक् चिन्तयति। अत्र यः प्रथमः पक्षः ङित् कित्व संबंध प्रतिपादनम्, तस्मिन् विषये एतद् वार्तिकं वर्तते। यत्र एवं भूतः विचारः अत्र समागतः यत् यदा ङकारः ककारयोः ङकार ककारयोः यदा अभावः वर्तते तर्हि तत्र ङित्व कित्वयोः विधानं कथं स्यात् तथा सम्बन्धः विधानं कथं स्यात् इत्यर्थः। अत्र ङकारोऽपि नास्ति ककारोऽपि नास्ति, तर्हि तौ इत्संज्ञकौ कथं भवितुम् अर्हतः? यदा इत्संज्ञकौ न भवतः तदा एतस्य सूत्रस्य स्वरूपं कथं स्यात्? कथम् अत्र सम्बन्धः विधानं भवितुम् अर्हति?
अत्र भाष्यकारः कथयति भाव्येते तर्हि अनेन गाङ्कुटादिभ्यः एणिन् ङित् भवति असंयोगाल् कित् भवति। अत्र कथयति भवतु न कित् ङित्व कित्व संबंध प्रतिपादन न भवति तर्हि ङित्व कित्व संबंध भावनं भवतु न। अत्र गाङ्कुटादिभ्यः यः एवं भूतः प्रत्ययः ईत् नास्ति ऋणित् नास्ति सः ङित् भवति। असंयोगात् लिट् इत्यनेन कित् भवति। अर्थात गाङ्कुटादिभ्यः परः यः इणित् प्रत्ययः सः ङित् भवति। अर्थात ङकारः तस्य इत् संज्ञकः भवति इत्यर्थः। स तु ङकारः एवं नास्ति यदा अन्ते स्यात् तदा तस्य संज्ञा स्यात्, यदा मध्ये स्यात् तदा इति संज्ञा स्यात्, यदा आदौ स्यात् तदा इति संज्ञा स्यात्। अत्र एवमेव कथ्यते सः ङकारः आदौ वा भवेत्, मध्ये वा भवेत्, अन्ते वा भवेत्, कुत्रापि भवेत् तस्य इति संज्ञा भविष्यति। अत्र देश विशेषस्य अपेक्षा नास्ति। क्यों कथम तत्र इद्धर्माक्रान्तत्वमेव तस्य विचारः वर्तते। अत्र इतां यः धर्मः सः कीदृशः अश्रूयमाणानपि कार्यं प्रति विशेषकत्वं तेषां जायते इताम्। एवं रूपेण अत्र विचारः भवति। भाष्यकारः कथयति भवतीति चेत आदेश प्रतिषेधः। अर्थात इत्थम् आदेशस्य भावनां चेत् करिष्यन्ति तर्हि आदेशस्य प्रतिषेधोऽपि वक्तव्यः। कथं किं किं तात्पर्यम् एतस्य। अर्थात ङकार ककारौ इतौ आदेशौ प्राप्नुतः। यत्र ङकारः भवति यत्र ककारः भवति तत्र तत्र ङकारौ ककारौ इतौ आदेशो तत्र इति आदेशः प्राप्नोति। तत्र अनयोः ङ इति ङित्, ङ इति ङित्, क इति कित् एवं रूपेण तत्र आदेशो भवति। तत्र प्रश्नः भवति भवान् कथयति यदा तत्र ङित् कित् भावनं क्रियते इदादेशस्य तर्हि आदेशस्य प्रतिषेधो वक्तव्यः। ङकार ककार ककारौ इतौ आदेशौ प्राप्नुतः। अत्र इत्नां तत्र अभाव स्वरूपं वर्तते। तो अभाव स्वरूप भाव तत्र विद्यमानस्य संज्ञा भवति। अविद्यमानस्य संज्ञा कथं स्यात् इति मत्वा आक्षेपति भाष्यकारः। कथं पुनः इति संज्ञो नाम आदेशः स्यात्। इति संज्ञा तत्र आदेशत्वेन कथं स्यात्। तत्र उच्यते तत्र वचन सामर्थ्यात् भविष्यति। किं हि वचनान्न भवति। यथा लोपस्य यथादेशत्वं वर्तते तथैव कारस्य इत्संज्ञकस्य भविष्यति। अत्रापि तादृशं स्वरूपं स्यात् तस्य। अत्र किं भवेत् आदेशेन किं भवति अस्थानिनः निवृत्तिः आदेशस्य च प्रवृत्तिर्भवति। अत्र स्थानिनिर्वर्त गकारः निवर्तेत। अत्र पूर्वमकारः आगच्छेत् अनन्तस्य संज्ञायां जातायां तस्यापि निवृत्तिः स्यात्। तो एवं विचारः अत्र जातः। भवतु न तत्र अपरः पक्षः भवति एवं तर्हि षष्ठी निर्दिष्टस्य आदेशः उच्यन्ते न चात्र षष्ठीं पश्यामः। अर्थात तत्र आदेशोद्भावनं यद् भवता कृतं वर्तते यत्र कुत्रापि आदेशाः भवन्ति
तत्र षष्ठे निर्दिष्टस्य आदेशः भवति। यथा इको एणस्य इकस्थाने एण् स्यात्। एवमेव अन्ये ये आदेश अन्यानि यानि आदेश विधायकानि सूत्राणि सन्ति तत्र सर्वत्र षष्ठ्यां निर्देशः भवति। अत्र तु षष्ठी निर्देशः नास्ति, तु पञ्चम्यां निर्देशः वर्तते। गाङ्कुटादिभ्यः णिन् ङित् एवं रूपेण। तर्हि कथमत्र आदेशत्वम् एतस्य स्यात्? भाष्यकारः कथयति एवं तर्हि षष्ठी निर्दिष्टस्य आदेशः उच्यन्ते न चात्र षष्ठीं पश्यामः। एतस्य समाधानं भाष्यकारः प्रयच्छति। गाङ्कुटादिभ्यः इत्येषा पञ्चमी अणित् इति प्रथमायाः षष्ठीं प्रकल्पयिष्यति दशमादित्यरस्य इति। अत्र गाङ्कुटादिभ्यः अणिन् अणित् ङित् एवं रूपेण। तत्र अणित् इति अणिति इति यत् पदं वर्तते प्रथमान्तत्वेन दृष्टं वर्तते तत्र षष्ठ्याः प्रकल्पनं स्यात्। षष्ठीं प्रकल्पयिष्यति यतो यत् सूत्रं वर्तते तस्मादित्युत्तरस्य। तो पञ्चमी निर्देशस्य तत्र अत्र षष्ठी निर्देशः भविष्यति। तर्हि यद् ङित् भिन्नः इत् भिन्नः णित् भिन्नः यः प्रत्ययः तस्य ङित् इति भवति, कित् इति भवति एवं रूपेण विचारः। इत्थम् अत्र एतस्य स्वरूपम् अत्र प्रतिपादितम्, किन्तु तथा न भवितुमर्हति। अतः अयमपि पक्षः अत्रैव निराकृतः वर्तते। तृतीयः पक्षः आगच्छति संज्ञाकरणम्। संज्ञाकरणं तर्हीदं गाङ्कुटादिभ्यः ङित् ङित् संज्ञो भवति। अर्थात् गाङ्गादेशात् धातोः कुटादिगण पठितात् धातोः यः इत् णित् भिन्नः प्रत्ययः सः ङित् संज्ञः भवति। एवं रूपेण तस्य व्याख्यानं कर्तुं शक्यते। एवमेव एतेभ्यः एव यः असंयोगात् परः लिट् भवति सः कित् संज्ञकः भवति। अत्र एवं विचारः कथं न भवति। तत्र वार्तिककारः कथयति संज्ञाकरणे किञ्चित् ग्रहणे असम्प्रत्ययः शब्दभेदात्। संज्ञाकरणे ङित् ग्रहणे असम्प्रत्ययः स्यात्। अत्र ज्ञानमेव न स्यात्। तत्र कारणं किमर्थं भवति? कथं तत्र असम्प्रत्ययः स्यात्? उच्यते शब्दभेदात्। यतोहि शब्दस्य भेदः वर्तते। कथं शब्दभेदः? अन्यो हि शब्दः ङित् इति, ङिति इति, अन्यः किति इति। तो अत्र कितीति ङितीति चिति अन्यः। तथा किद् ग्रहणेषु ङित् ग्रहणेषु च अनयोरेव सम्प्रत्ययः स्यात्। अत्र यदा कित् स्यात्, कित् इति संज्ञा स्यात्, ङित् इति संज्ञा स्यात्, तो यह कित् इति शब्दः वर्तते, ङित् इति शब्दः वर्तते, तो संज्ञा विधानेन अनयोरेव ग्रहणं स्यात्। कस्यचित् अन्यस्य ग्रहणं न स्यात् इति तात्पर्यम्। किद् ग्रहणेषु च अनयोरेव, अर्थात् कित् इति पदस्य ङित् इति पदस्य एव ग्रहणं स्यात्। यस्य संज्ञाकरणं क्रियते तस्यैव ग्रहणं क्रियते। यथा अदेङ् गुणः इति सूत्रेण अत एङ् अनयोः गुण इति संज्ञा क्रियते, तर्हि गुणपदेन अत इत्यस्य एङ् इत्यस्यैव ग्रहणं क्रियते। एवम् अत्रापि यदा तस्य प्रत्ययस्य ङिति इति संज्ञा असंयोगा लिट् कित् इति सूत्रेण तत्र कित् इति संज्ञा क्रियते, तर्हि तत्र ङिति इत्यस्य ग्रहणं स्यात्, किति इत्यस्य ग्रहणं स्यात्, अन्यस्य ग्रहणं न स्यात्। एवं रूपेण कथं तत्र ग्रहणं न स्यात्?
उच्यते कृत्रिमा कृत्रिमयोः कृत्रिमे कार्य संप्रत्ययः इति न्यायात्। यह कृत्रिम भवति अकृत्रिम भवति उभयो ग्रहण प्रसंगे तत्र यह कृत्रिमः भवति तस्यैव ग्रहणं स्यात् अन्यस्य ग्रहणं न स्यात्। अतः अत्र संज्ञायाः अनुपलब्धिः वर्तते तेषां ग्रहणमेव न भवेत्। तर्हि उच्यते भवतु न चतुर्था पक्ष आश्रियते तद्वति देशः तर्ह्ययम्। अर्थात इदं सूत्रं संज्ञा सूत्रं न भवेत् न च परिभाषा सूत्रं भवेत् अपितु अतिदेश सूत्रत्वेन एतस्य ग्रहणं क्रियते। तद्वति देशः तद्वत् अतिदेशः तर्ह्यम् गाङ्कुटादिभ्यः अणित् ङिद्वद् भवति। अर्थात गाङ्गादेशात् कुटादिगणे पठितात् धातोः यह एवं भूतः प्रत्ययः इत् अथवा णित् नास्ति स ङिद्वद् भाव ङिद्वद् भवति। अर्थात ङित्व धर्मवान् भवति कित्व धर्मवान् भवति इत्यर्थः। असंयोगा लिट्कित् इत्यनेन कित्वत्वं तस्य कित्वद् भावः तत्र क्रियते। तत्र प्रश्नः भवति यत्र कुत्रापि अतिदेशः क्रियते तत्र वतेः निर्देशः भवति। यथा स्थानिवधातो नल विधौ स्थानिवदादेशो नल विधौ इति सूत्रे अत्र स्थानिवत् इति वतिकरणं वर्तते। एवं अन्यत्रापि यत्र कुत्रापि अतिदेशः वर्तते तत्र वतिकरणं वर्तते। अचः परस्मै पूर्वविधौ इत्यत्रापि स्थानिवत् इत्यस्य अनुवृत्तिर्भवति। तो यथा स्थानिवदादेशो नल विधौ इत्यादिषु वति निर्देशः भवति तथा अत्र वति निर्देशः नास्ति। वति निर्देशाभावात् कथमस्य तावत् अतिदेशत्वं भवितुमर्हेत्। कथम् इदं सूत्रम् अतिदेश सूत्रं स्यात् इति विचारः भवति। अतएव उच्यते स तर्हि वति निर्देशः कर्तव्यः। अर्थात् अत्रापि सूत्रे गाङ्कुटादिभ्यो णिन् ङिद्वत् एव रूपेण सूत्रं स्यात्। एतस्य केवलं ङित् इति न सूत्रं स्यात्। चेन्न तथा क्रियते तर्हि तस्य अतिदेशत्वमपि न सिद्ध्येत्। न हि अन्तरेण वतिम् अतिदेशः गम्यते। भाष्यकारः कथयति यदा वति ग्रहणं नास्ति तर्हि तत्र अंतरेणापि वतिम् न हि अंतरेण वतिम् अर्थात वति निर्देशं विना अत्र अतिदेशस्य ज्ञानं न भवितुमर्हति इत्यर्थः। अत्र उच्यते भाष्यकारः समाददाति एवं नास्ति। लोके तादृशः प्रयोगः दृश्यते वति निर्देशं विनापि तत्र अतिदेशः गम्यते। कथम् एष ब्रह्मदत्तः इत्युच्यते। अब्रह्मदत्तं ब्रह्मदत्तः इत्याह ते मन्यामहे ब्रह्मदत्तवद अयं भवति। अर्थात यह ब्रह्मदत्तः नास्ति तस्य कृते ब्रह्मदत्तः इति प्रयोगः क्रियते। यदा सः ब्रह्मदत्तः नास्ति तर्हि पुनः कथं तस्य विषये ब्रह्मदत्त इति प्रयोगः। तेन ज्ञायते यत् वति निर्देशं विनापि तत्र अतिदेशस्य बोधः भवितुं शक्यते।
ते मन्यामहे अब्रह्मदत्तम अयम हम ब्रह्मदत्तवत् अयम भवति इत्यर्थः। यदा अब्रह्मदत्ते ब्रह्मदत्त इति तत्र व्यवहारः तेन ज्ञानं भवति यत् यद्यपि अयं ब्रह्मदत्तः नास्ति तथापि अयं ब्रह्मदत्तवत् वर्तते इति कृत्वा एतादृशः व्यवहारः। एवं इहापि आङ्गितं ङित् इत्याह, यः अङ्गित् वर्षः ङित्वत् भवति। तात्पर्यं किं भवति? ङित्वत् इति गम्यते। ङित् इत्यर्थात् ङित्वत् भवति सः। अकितं यदा कित् उत्युच्यते तर्हि ज्ञायते कित् भवति अर्थात् किद्वत् भवति इति ज्ञायते। तत्र केचन दोषाः अपि भवितुमर्हन्ति। कः दोषः भवति उच्यते तावत्। तत्र दोषः भवति, भाष्यकारः स्वयमेव दोषम् उद्भावयति। तदवत् अतिदेशे अकिद् विधि प्रसंगः। अत्र तदवत् अतिदेशे अगितम् उद्दिश्य यः विधि भवति सः अत्रापि प्राप्नोति। कश्च विधिः? तत्र सूत्रं वर्तते सृज दिशोर् झल्यमक् इति। सृज दिशोर् झल्यमक् इति इत्यत्र कः विचारः वर्तते इति तावत् विचार्यते। अत्र सूत्रं तत्र अकित् विषये तत्र अम् इति आगमं विदधाति। एतस्य सूत्रस्य तात्पर्यं वर्तते यत् सृज दिशोः अनयोः अमागमः स्यात् झलादौ अकिति परे। तत्र दद्रष्ट ददर्शित इति प्रयोगः तत्र दत्तः वर्तते। अत्र भाष्यकारः अपि वदति सृज दृशोर्झल्यमकिति सिसृक्षति दिदृक्षते अकिल लक्षणो अमागमः प्राप्नोति। अत्र एतद् विषये कैयटः प्रतिपादयति यत् कार्यातिदेश विषये यस्य कार्यस्य विधानाय सः अतिदेशः क्रियते तत्कार्यमेव तेन संपाद्यते, न भिन्नं कार्यं संपाद्यते। कथयति कार्यातिदेशे तत्प्रतिबद्धानि कार्याणि व्यपदेशम् अन्तरेणापि भवन्ति इति गुणनिषेधादीनाम् एव अतिदेशः। अमागमस्तु स्वाश्रयः केन निवार्यते? अर्थात् कार्यातिदेश प्रतिदानि यानि कार्याणि तत्र व्यपदेशम् अन्तरेणापि भवन्ति। व्यपदेशः मुख्य व्यवहारः, तस्य मुख्य व्यवहारं विना भवितुमर्हन्ति। गुणनिषेधादीनाम् एव अतिदेशः, तो गुणनिषेधादीनाम् एव अतिदेशः भवति। अयं तु अमागमः। अमागमः कस्य भवति? यः अकित् सृज दृश् वर्तते तस्य अमागमः स्वाश्रयः, तस्य निवारणं न भवति। यथा ब्राह्मणवत् अतिदेशः क्षत्रियस्य स्वाश्रयं युद्धादि न निवर्तयति। यथा कस्मिंश्चित् क्षत्रिये ब्राह्मणोऽयं
इति रूपेण ब्राह्मणवत् देशः वर्तते। सः ब्राह्मणवत् आचार विचारं स्वाध्यायादिकं विदधाति, किन्तु कदाचित् कश्चन अन्यः शूरः तम आह्वयति युद्धार्थं, तर्हि सर्वं परित्यज्य स्वाश्रयेण युद्धादित कार्यं तस्मिन् प्रवर्तते स्वयमेव। यतो तस्य तादृश स्वभावः। तथैव यः अकित् वर्तते, यः सृज धातुः दृश्य धातुः, तर्हि अकित् झलि परे तत्र अमागमः स्यादेव, तस्य निवारणं न कर्तुं शक्यते। एवं रूपेण अयं दोषः प्राप्नोति, तस्य निवारणं कर्तव्यम्। पुनः वार्तिककारः समादधाति भाष्यकारश्च, सिद्धं तु प्रसज्य प्रतिषेधात्, अर्थात् तत्र सिद्धं दोषः न भवति, सिद्धमेतत्। कथं? सृज दिशोर्झल्यमकित्, अकिति यत् यत् सूत्रं वर्तते, तत्र अकिति यत् पदं, तत्र कर्मधारय नारायण, तत्र नय समासः नास्ति, न किति अकित्, अर्थात् तत्र अकिति इत्यत्र पर्युदासः अर्थः तत्र नयः नास्ति, न श्रीयते। कस्यार्थः श्रीयते? तर्हि प्रसज्यायं प्रतिषेधः क्रियते, अर्थात् प्रसज्य प्रतिषेधः नय अर्थात् तत्र उच्यते, किति न भवति इत्यर्थः। अर्थात् किति परे किति झलादौ किति परे न भवति। यः कित् वर्तते तस्य भवति एवं नास्ति, किति झलादौ इत्यत्र न भवति। सर्वत्र सन्नन्तात् आत्मने पद प्रतिषेधः, सर्वेषु पक्षेषु सन्नन्तात् आत्मने पदं प्राप्नोति, तस्य प्रतिषेधः करणीयः। यथा उच्चुकुटिशति नीचुकुटिशति, यदा अत्र ङित् विधानं भवतः कृतं स्यात् कुटादि धातोः, कुटादि पठित धातोः, तर्हि अत्रापि उच्चुकुटिशति नीचुकुटिशति, अत्रापि आत्मनेपदं स्यात्। यतो ङित् विधानं भवतः क्रियते, तर्हि अत्र आत्मनेपदं स्यात् ङित्वात्। तस्य प्रतिषेधः कथनीयः, अर्थात् तस्य वारणं कथं भवतु बर्हे। भाष्यकारः समादधाति, सिद्धं तु पूर्वस्य कार्यातिदेशात्, तत्सिद्धमेतत्, अर्थात् एतस्य प्रतिषेधः सिद्धः वर्तते। कथं सिद्धः? पूर्वस्य यत् कार्यं तत् अतिदिश्यते, अर्थात यत् कार्य विधानम तत्र अतिदेशः क्रियते, तेन अतिदेश विधानेन तदेव कार्यं स्यात्, तद् भिन्नं कार्यं न भवितुमर्हति। अत्र प्रश्नः भवति, यत् विशिष्टम् अत्र ङित् कार्यम् अतिदिश्यते, न सर्वस्य विधानं, तदत्र प्रश्नः भवति, किम् तत्र यदा एवं विधानं किमपि वाक्यं नास्ति, तर्हि कथम् एतस्य ज्ञानं स्यात्? यत् यत् कार्य विधानाय एतद् वर्तते, अतिदेश विधानं वर्तते, तदेव कार्यं स्यात्, न किमपि न स्यात्। तर्हि सिद्धं तु पूर्वस्य कार्यातिदेशात् इति यद् वाक्यं भवतः कात्यायनस्य वर्तते, किं तद् विधिवाक्यरूपेण स्वीकर्यं स्यात् वा इति तात्पर्येण भाष्यकारः आक्षेपति। किं वक्तव्यमेतत्? पुनः समादाति, नहीं,
एतस्य कथनस्य आवश्यकता एव नास्ति। तर्हि वाक्यं विना एतस्य ज्ञानं कथं भवितुमर्हति? कथम् अनुच्यमानं गम्यते? तदा उच्यते सप्तम्यर्थेऽपि वतिर्भवति। एवं नास्ति यत् प्रथमान्ते एव अर्थे वति स्यात्, सप्तम्यर्थेऽपि वतिर्भवति। तद् यथा मधुरायाम् इति मधुरावत्, मधुरायाम् इव, यथा मधुरायाम् एवं दृश्यते तथा अत्रापि दृश्यते। तो मधुरावत् पाटलिपुत्र मधुरावत् इति एवं पाटलिपुत्रे इव दृश्यते इति पाटलिपुत्रवत्। एवं रूपेण सप्तम्यर्थेऽपि वतेः विधानात् अत्र तथा भवितुमर्हति। अत्रापि ङिति इव, तो ङिति इव इति ङित्वत्, अर्थात ङिति परे यत् कार्यं भवति तत् कार्यम् अत्रापि स्यात्। ङित्वत् कितीव इति किद्वत्। एवम् अर्थम् अत्र ज्ञानं स्यात्। अस्तु, तावत् स्वीक्रियते। वति निर्देशं विनापि सप्तम्यर्थे वतेः विधानात् एवं रूपः अर्थः ज्ञातुं शक्यते। तर्हि पुनः अत्र आक्षेपः भवति, अथ किमर्थं पृथङ्गित् कितौ क्रियेते, न सर्वं किदेव स्यात् गिदेव। अत्र सूत्रद्वयं निर्दिष्टं वर्तते। गाङ्गुटादिवणिन्गित्, अनन्तरं सूत्रं वर्तते असंयोगाल्लिट्कित्। प्रश्नः भवति किदेव वा स्यात् ङिदेव वा स्यात्, उभयोः विधानं किमर्थम् इत्यर्थः। अथ किमर्थं पृथक् ङित् कितौ क्रियते, अर्थात एकेन सूत्रेण तत्र ङित् क्रियते, एकेन सूत्रेण तत्र कृत् क्रियते। कथम एवं क्रियते? किं न एवं स्यात् सर्वं ङिदेव स्यात्, यतो हि ङित् निमित्तं यत् कार्यं तत् कित् निमित्तेऽपि भवति। एवं सर्वत्र तथा स्यात्, न सर्वं ङिदेव स्यात् किदेव वा, कथं न क्रियते इति प्रश्नः। अर्थात अत्र प्रश्नस्य आशयः अयं वर्तते, तत्र अनुबन्धानां तत्र संयोजनं किं भवति? कार्यार्थम्। यदा एकेनैव अनुबन्धेन गुणनिषेधस्य तत्र विचारः भवितुमर्हति, तर्हि तदेव तस्यैव कार्यस्य विधानाय अपरस्य अनुबन्धस्य का आवश्यकता वर्तते? एवं प्रश्नः भवति। भाष्यकारः समादधाति, पृथक् अनुबन्धत्वे प्रयोजनं वचिष्वपि यजादीनाम् असंप्रसारणं सार्वधातुकचङ्गादिषु इति अत्र विचारः भवति। किं तात्पर्यम् एतस्य? भाष्यकारः स्वयमेव एतस्य सम्यक् व्याख्यानं विदधाति। पृथक् अनुबन्धत्वे प्रयोजनं वचिष्वपि यजादीनां, पृथक् अनुबन्धत्वे प्रयोजनं वचिष्वपि यजादीनाम् असंप्रसारणं सार्वधातुके चङ्गादिषु च। अर्थात पृथक् अनुबन्धत्व विधानेन वचिष्वपि यजादीनां किति इति सूत्रेण तत्र संप्रसारण विधानं न भवति। यतो हि कित् विषये तत्र तेन सूत्रेण संप्रसारणं स्यात्, तत्र अकित् विषये न स्यात्। अत्र ङित् विधानं भवति। ङित् विधानस्य तत्र सत्त्वात् अत्र संप्रसारणस्य स्वरूपं न स्यात्।
यदा एकमेव विदध्यात् तर्हि तत्र संप्रसारण प्रसंगः स्यात् इति तात्पर्यम्। एवं सार्वधातुके प्रयोजनम् यथा इह भवति सुप्तः सुप्तवान् एवं स्वपिता स्वपिता इत्यत्र प्राप्नोति। अर्थात् सुप्तः सुप्तवान् अत्र स्वपधातोः तः प्रत्ययः सुप्तः इत्यत्र सुप्तवान् इत्यत्र तवतु प्रत्ययः। अत्र कृति परे बचिस्वपेदादिनां सूत्रेण संप्रसारणे सति अत्र संप्रसारण पूर्व रूपाधिकारे सति सुप्तः सुप्तवान् इति रूपं जायते। तस्मादेव स्वपधातोः तत्र लट्लकारस्य प्रथम पुरुषस्य द्विवचनस्य तस् इति प्रत्यये मध्यम पुरुष द्विवचनस्य थस् इति प्रत्यये परे अत्र स्वप तस् स्वप थस् इत्यत्र इडागमे स्वपितस् स्वपिथस् इत्यत्र तस् प्रत्ययः थस् प्रत्ययः अपित सार्वधातु संज्ञकः वर्तते। तस्मात् हेतोः सार्वधातु अपिति सूत्रेण तत्र गिद्वद्भावः भवति। तेन गिद्वत् स्यात् यदा गितेव कित् कितेव गित एवं रूपेण किंचित् विचारः भवितुमर्हेत् तर्हि अत्रापि संप्रसारणे सति सुपितः सुपिथः इति रूपं स्यात् स्वपिता स्वपिता इति रूपं स्यात् इति अयं दोषः प्रवर्तते। एवं चङ्गादिषु च प्रयोजनं वर्तते। प्रश्नः भवति अत्र चङ्गादिति कथनेन तत्र आदिपदेन केषां प्रत्ययानां ग्रहणं भवति। उच्यते चङ् आङ् नजिङ् ग्वनिप् अथङ् नङ् एतेषां प्रत्ययानां ग्रहणं भवति। चङ् विषये यथा वर्तते यथे भवति शूनः शूनवान् इति एवं अशिष्ययत् इत्यत्र प्राप्नोति। अत्र श्वी धातुः वर्तते। यदा तस्मात् तः प्रत्ययः क्रियते तवत् प्रत्ययः क्रियते कित्वा तत्र संप्रसारणे सति दीर्घे च सति शूनः शून्वात् इति रूपं जायते। तस्मादेव श्वी धातोः लुक् लकारे यदा चङ् प्रत्ययः क्रियते चङ्गित् भवति। ङित्वात् अत्रापि संप्रसारणं चेत् भवेत् तर्हि अशु शुवत् इति रूपं स्यात् अशु शुयत् इति रूपं न स्यात्। एवमेव अङ् विषये यथा अत्र वच धातुः वर्तते एवमेव अत्रापि श्वी धातुः वर्तते। अत्रक्ता प्रत्यये कृते सति शूनः उक्तः इति रूपं जायते। यदा अत्रैव अङ् भवति अस्य ख्यातिभ्यो अङ् इत्यत्र अवोचत् इत्यत्र भवति। वचुम् इत्यत्र उम् आगमे सति अवोचत् रूपं सिद्ध्यति। अत्रापि किमस्ति अङ् प्रत्ययः साङ्गित वर्तते। अत्रापि संप्रसारणे कृते सति अवोचत् इति रूपम् अश्वत् इति रूपं न भवितुमर्हति। एवं नजिङ् प्रत्यय विषये यदा स एव स्वप् धातुः तस्मात् अक्ता तवतु सति सुप्ता सुप्तवान् इति रूपं जायते संप्रसारणे सति। एवं नजिङ् प्रत्यय अत्र स्वप्नक् इति रूपं जायते। अत्रापि ङित् परे अत्रापि संप्रसारणस्य प्रसंगः स्यात् किन्तु न भवति सः। एवं वनिप् प्रत्ययः यथा ईश धातोः ता प्रत्यय तवतु प्रत्यय यज धातोः ता तवतु प्रत्यय कृते सति इष्टम् इष्टवान् इति रूपं भवति संप्रसारणे सति। एवं
ग्वनि प्रत्यय कृते सति यज्वा इति रूपं जायते अत्रापि संप्रसारणं स्यात् तर्हि इज्वा इति रूपं स्यात् संप्रसारणं स्यात् अत्र एवमेव अथङ् प्रत्यय विषये यथा वस धातोः ता प्रत्यय कृते संप्रसारणादि कार्ये सति उषितः इति रूपं भवति एवं अथङ् प्रत्यय कृते आवसथः इत्यत्रापि संप्रसारणे सते ओषथा इति रूपं स्यात् आवस्था इति न स्यात् एवं नङ् प्रत्यय विषये यत् तस्मादेव यज धातोः यदाक्ता प्रत्ययः क्रियते तथा प्रत्यय कृते सति संप्रसारणे वचिष्वपिति सूत्रेण संप्रसारणे सति अत्र इष्टम् इति रूपं भवति तस्मादेव यज धातोः नङ् प्रत्ययः क्रियते तदा कितापि ङित् भवति ङितपि कित् भवति तर्हि अत्रापि यज्ञः इत्यत्रापि कित्वं मत्वा अत्रापि संप्रसारणे सति यज्ञः इति रूपं स्यात् यज्ञः इति रूपं न भवति एवमेव अग्रे दोषः दीयते तत्र प्रयोजनं दीयते जाग्रो गुणविधिः जागरतेः अगुणविधि प्रयोजनम् एतत् सूत्रस्य प्रयोजनं किमस्ति यत्र जागरतेः अगुण विधिः प्रयोजनं यथा जागृतः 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 इत्यत्र अङिति इति पर्युदासः अत्र अङिति पर्युदासात् अत्र जागरो तत्र जागृधातु अत्र गुणस्य प्रतिषेधः भवति तेन जागृतः जागृतः अन्यथा अत्रापि गुणस्य एवं जागरितः जागृतवान् इत्यत्रापि प्राप्नोति तत्र यतोहि अत्र कित् वर्तते तत्र ङित् विषये प्रतिषेधः अत्र तु अङित् अस्ति जागरितः इत्यत्र अत्रापि स्यात् अपरः एतस्मिन् विषये वदति भाष्यकारः तत्र अपरः इत्यनेन तत्र पक्षान्तरं प्रस्तौति जाग्रो गुणविधिः जागर्ते गुणविधि प्रयोजनम् यथा अत्र जागरितः जागृतवान् अत्र ङित् विधानेन जागृधातोः यत्र कित् वर्तते तत्र जाग्रो तत्र गुणविधिः भवति यत्र ङित् वर्तते तत्र गुणविधिः न भवति अतः जागृतः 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 इत्यत्र न प्राप्नोति यतोहि अत्र तस् प्रत्ययः थस् प्रत्ययः सार्वधातुक संज्ञकः तत्र अपित् वर्तते ततः अत्र ङित्वत्वं वर्तते कुटादीनाम् इट् प्रतिषेधः कुटादीनाम् इट् प्रतिषेधः प्रयोजनम् अत्र ङित् विधानेन तत्र इडागमः न भवति यथा लूत्वा धूत्वा श्रीकः किति इति प्रतिषेधः प्राप्नोति एवं नुबिता धुबिता अत्र प्राप्नोति अतः अत्र न स्यात् तत्रैव स्यात् इति कृत्वा अत्र ङित्करणं क्रियते त्वायां कित् प्रतिषेधश्च त्वा प्रत्यय से कित् तत्र वैकल्पिकः कित्व प्रतिषेधः भवति अत्वायां कित् प्रतिषेधः प्रयोजनं किंच इट् प्रतिषेधः अत्र कित् प्रतिषेधः कथ्यते इट् प्रतिषेधः कथं न कथ्यते अत्र उच्यते अदेशेयं च पठितः त्वायं च कृत् प्रतिषेधः अदेशेयं पठितः त्वायं च कित्व प्रतिषेधः यथा इह भवति देवित्वा सेवित्वा नत्वा सेट् इति कित्व प्रतिषेधः एवं कुटित्वा पुटित्वा अत्रापि प्राप्नोति अत्र त्रापि तादृशः प्रतिषेधः तस्य प्रतिषेधस्य अर्थात् कुटित्वा पुटित्वा इत्यत्र गुणस्य प्रतिषेधः भवेत् कित्वात् अतएव भवति यत्र कित्वस्य प्रतिषेधः भवति तर्हि देवित्वा सेवित्वा अत्र कित्वस्य प्रतिषेधात् अत्र गुणः भवति दिवधातुः शिवधातुः तथैव अत्रापि स्यात् किन्तु अत्र नत्वा सेट् इति कित्व प्रतिषेधः भवति सेडित्वा कितना भवति अथवा देशे एव अयं च पठितः त्वायां कृत प्रतिषेधः इट प्रतिषेधः
उभयो कथनम उचितं वर्तते। कित् प्रतिषेधः भवति, इट् प्रतिषेधः भवति। कित् प्रतिषेधस्य उदाहरणं तत्र दत्तम्। कित् प्रतिषेधस्य उदाहरणं वर्तते देवित्वा सेवित्वा इति। इट् प्रतिषेधः यथा भवति लूत्वा धूत्वा, श्रीयुकाः किति इति नेन तत्र एवं नुवित्वा धुवित्वा अत्रापि प्राप्नोति, तस्य प्रतिषेधः वक्तव्यः। भाष्यकारः कथयति स्यादेतत् प्रयोजनं यदि यस्य नियोगतः अतिदेशिकेन ङित्वेन औपदेशिकं कृत्तव्याधेत्। अर्थात एतानि प्रयोजनानि भवितुम् अर्हन्ति कदा, यदि यस्य नियोगतः अर्थात स्वाभाविक रूपेण आतिदेशिकेन ङित्वेन औपदेशिकस्य कित्तस्य बाधा भवितुम् अर्हति। सत्यपि तु ङित्वे किद् एव एष, अर्थात ङित् विधानेपि सः किदेव भवति। तस्मात् नूत्वा धूत्वा इत्येव भवितव्यम्। नूत्वा धूत्वा इत्येव भवति गाङ्गुटादिभ्य एवं रूपेण तत्र भूयान् विचारः भाष्यकारेण तत्रत्य कैयट ग्रन्थेन प्रदीपेन नागेशभट्टेन च सम्यक्तया विहितम्। अत्यन्तं शोभनं तत्र व्याख्यानं भगवता भाष्यकारेण एतत् सूत्रस्य विहितम् इत्येव उक्त्वा सर्वान् प्रणम्य विरमामि। सर्वेभ्यो नमः। जयति संस्कृतं, जयतु भारतम्।